अथ त्रयोदशोऽध्यायः श्रीशुकवाच मनोर्विव स्वतः पुत्रः श्रदेव इति श्रुतः सप्तमो वर्तमानो यस्तधपत्याणि मे शृणु टर्यातिरेव च नरिष्यन्तोऽथ नाभागः सप्तमो दिष्ट उच्यते करुषश्च पुरुषद्रश्च दशमो वसु मान्स्मृतः स्मृतः मनोर्वैवस्वतस्यैते दशपुत्रा परन्तप आदित्या वसवो रुद्रा देवा मरुद्गणाः अश्विना वृभवो राजन् निन्ध्रस्त्येषां पुरन्दरः कश्यपोत्रिर्वसिष्ठश्च गौतमः जमदग्निर्भरद्वाज इति सप्तर्षयः स्मृताः अत्रापि भगवज्जन्म कश्यपादधीतेरभूत् आदित्या नाम वरजो विष्णोर्वामणरूपधृक् संक्षेपतो मयोक्तानि सप्तमन्वन्तराणि ते भविष्याण्यत वक्ष्यामि विष्णो च विवस्वतश्च द्वे जाये विश्वकर्मसुतेबुभे सञ्ज्ञाछाया च राजेन्द्र ये प्रागभिहिते तव त्रृतीयाम्बडवामेके तासां तास्त्रयः यमो यमीश्राददेवश्छायाश्च सुताञ्चृणु सा भरणिस्तपति कन्या भार्यासंभरणस्य या शनैश्चरस्तृतीयो भूदश्विनो वडवात्मजो अष्टमेन्तर् अयते स मणुः निर्मोकविरजस्काद्याः नृप तत्र देवासुतपसो विरजा अमृतप्रभाः तेषाम् विरोचन सुतो बलिरिन्द्रो भविष्यति दत्वे माम् याचमानाय विष्णवे ह्यः पदत्रयम् राध्रमिन्द्रपदम् हित्वा ततसिद्धिमवाप्स्यति योऽसौ भगवता बद्धः प्रीतेन सुतले पुनः निवेशितोऽधिके स्वर्गादधुनास्ते स्वराडिव गालवो दीप्ते मां रामो द्रोणपुत्रकृपस्तथा ऋष्यशृङ्ग पितास्माकं भगवान् बादरायणः इमे सप्तर्ष यस्तत्र भविष्यन्ते स्वयोगतः इदानीमासते राजन् स्वे स्व आश्रममण्डले देवगुह्यात् सरस्वत्यां सार्वभौम इति प्रभुः स्थानं पुरन्दराद्धृत्वा बलये दास्यतीश्वरः नवमो दक्षसवर्णेर्मणोर्वरुणः सम्भवः भूतकेतुर्दीप्तकेतुर् इत्याद्यास्तत्सुतानृप पारामरीचे गर्भाद्या देवा इन्द्रोद्भुतः स्मृतः द्युतिमत्प्रमुखास्तत्र भविष्यन्तृषयस्ततः आयुष्मतोम्भुधारायां वृषभो भगवत्कला विविता येन सम्राद्धां त्रिलोकीं मोक्ष्यतेद्भुतः दशमो ब्रह्मसवर्णेर् उपश्लोकसुतो महान् तत्सुत भूरिशेनाद्य अविष्मत्प्रमुखा द्विजाः अवेष्मान् सत्यो जयो मूर्तिस्तदद्विजाः सुवासनविरुद्धाद्या देवाशम्भुसुरेश्वरः विश्वक्सेनो विशोच्यां तु शम्भो सख्यं करिष्यति जातस्वांशेन भगवान् गृहे विश्वसृजो विभुः मनोर्वै धर्मसवर्णेरेकादशम आत्मवान् अनागतास्तत्सुताश्च सत्यधर्मादयो दश विहङ्गमा कामगमा निर्वाणरुच इन्द्रश्च वैधृतस्तेषां ऋषयश्चारुणादयः आर्यकस्य सुतस्तत्र धर्मसेतुरिति स्मृतः वैधृतायां हरेरंशस्त्रिलोकीम् धारयिष्यती भविता रुद्रसावर्णे द्वादशमो मनुः देववानुपदेवश्च देवसृष्टादयः सुताः हृतः धामा च तत्रेन्द्रो देवाश्च हरितादयः ऋषयश्च तपोमूर्तेस्तपस्व्याग्नेन्द्रकादयः स्वधामाख्यो हरेरंशः साधयिष्यति तन्मनोः अन्तरं सत् त्यसगसः सूणृताया सुतो विभुः मनुस्रयो दशो भाव्यो देवः सावर्णीरात्मवान् चित्रसेन विचित्राद्य देवः सावर्णिदेहजाः देवासु कर्मसुत्रामसंज्ञा इन्द्रो दिवस्पतिः निर्मोकतत्त्वधर्षाद्य भविष्यन्तृषयस्तदा देवहोत्रस्य तनय उपहर्तादिवस्पतेः योगेश्वरो हरेरंशो बृहत्यां सम्भविष्यति मनोर्वायिन्द्रसवर्णेश्चतुर्दशमयेष्यते ओर्गम्भीरबुद्ध्याद्य इन्द्रावर्णिवीर्यजाः पवित्राश्चक्षुषा देवाः शुचेरिन्द्रो भविष्यति अग्निर्बाहु शुचे शुद्धो मागधाद्यास्तपस्विनः सत्रायनस्य तनयो बृहद्बानुस्तधा हरिः वितानाया वितायिता। जंश्चतुर्दशैतानि त्रिकालानुगतानि ते प्रोक्तान्ये भीर्मितः कल्पो युगसाहस्रपर्ययः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायामष्टमस्कन्धे मन्मन्तराणुवर्णनं नाम त्रयोदशोऽध्यायः